ओम परमात्मने नमः। ओम तत्सत। श्रीमद् भगवद गीता। धृतराष्ट्रवाच धर्म क्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पांडवाश्च किं कुर्वत् संजय। पदच्छेद या सरलीकरण। धर्म क्षेत्रे कुरुक्षेत्रे समवेताः युत्सवः मामकाः पांडवाः च एव किम अकुर्वत् संजय। यहाँ पर हर पद का अलग अलग पदच्छेद किया गया है। दृष्ट्वा तु पांडवानीकं व्यूढ़ं दुर्योधनस्तदा आचार्यमुपसंगम राजा वचनं ब्रवीत। अब इसका सरलीकरण। दृष्ट्वा तु पांडवानीकं व्यूढ़ं दुर्योधनः तदा आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत। अगला श्लोक। पश्यतां पांडुपुत्राणाम् आचार्य महतीं चमूं व्यूढ़ां द्रुपदपुत्रेण तव शिष्येण धीमता। इसका सरलीकरण। पश्य एतां पांडुपुत्राणाम् आचार्य महतीं चमूं व्यूढ़ां द्रुपदपुत्रेण तव शिष्येण धीमता। आगे। ओम अत्र शूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरजित कुन्तिभोजश्च शैबश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अत्र सरलीकरण है। अत्र शूराः महेश्वासाः भीमार्जुन समाः युधि युधानः विराटः च द्रुपदः च महारथः धृष्टकेतुः चेकितानः काशीराजः च वीर्यवान् पुरजित कुन्तिभोजः च शैब्यः च नरपुङ्गवः युधामन्युः च विक्रान्तः उत्तमौजाः च वीर्यवान् सौभद्रः द्रौपदेयाः च सर्वे एव महारथाः। श्लोक संख्या 7। अस्माकं तु विशिष्टाये तानि वेद दुजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। सरलीकरण। अस्माकं तु विशिष्टाः ये तान् निबोध दुजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। श्लोक 8। भवान् भीष्मश्च कर्णश्च कृपश्च समतिञ्जयः अश्वस्थामा विकर्णश्च सौमदत्तिस्तथैव च। इसका सरलीकरण। भवान् भीष्मः च कर्णः च कृपः च समतिञ्जयः अश्वस्थामा विकर्णः च सौमदत्ति तथा एव च। श्लोक 9। अन्ये च बहवः शूरा मदर्थे त्यक्त जीविताः नानास्त्रस्त्र प्रहणाः सर्वे युद्ध विशारदाः। सरलीकरण। अन्ये च बहवः शूरा मदर्थे त्यक्त जीविताः नानास्त्र प्रहणाः सर्वे युद्ध विशारदाः। श्लोक 10। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तुदमे तेषां बलं भीमाभिरक्षितं। सरलीकरण। अपर्याप्तं तत् अस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीमाभिरक्षितं। श्लोक 11। अयनेषु च सर्वेषु यथाभागं वस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। सरलीकरण का। अयनेषु च सर्वेषु यथाभागम् अवस्थिताः भीष्मम् एव अभिरक्षन्तु भवन्तः सर्वे एव हि।
12 तस्य संजनयन हर्षम कुरुवृद्धः पितामहः सिंहनादम विनोदोच्चैः शंखम दद्मौ प्रतापवान। सरलीकरण। तस्य संजनयन हर्षम कुरुवृद्धः पितामहः सिंहनादम विनद्य उच्चैः शंखम दद्मौ प्रतापवान। श्लोक 13 तथा शंखाश्च भैरश्च पड़वानक गोमुखाः सहसैवाभ्यहन्नन्त सा शब्दस्तुमुलो अभवत्। ओम। सरलीकरण। ततः शंखाः च भैर्यः च पड़वानक गोमुखाः सहसा एव अभ्यहनन्त सा शब्दः तुमुलः अभवत्। श्लोक 14 तथा श्वेतैर्हैर्युक्ते महति सन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शंखौ प्रदद्मतु। ओम। सरलीकरण। तथा श्वेतैर्हैः युक्ते महति सन्दने स्थितौ माधवः पाण्डवः चैव दिव्यौ शंखौ प्रदद्मतु। ओम। श्लोक 15 पांचजन्यं ऋषिकेशो देवदत्तं धनंजयः पौंड्रं दद्मौ महाशंखं भीमकर्मावृकोदरः। सरलीकरण। पांचजन्यं ऋषिकेशः देवदत्तं धनंजयः पौंड्रं दद्मौ महाशंखं भीमकर्मावृकोदरः। श्लोक 16 अनंत विजयं राजा कुंती पुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। सरलीकरण। अनंत विजयं राजा कुंती पुत्रः युधिष्ठिरः नकुलः सहदेवः च सुघोषमणिपुष्पकौ। श्लोक 17 और 18 काशश्च मर्मे श्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्विकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहु शंखान् दद्मु पृथक् पृथक्। सरलीकरण। काश्यः च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्न विराटः च सात्विकी च अपराजितः द्रुपदः द्रौपदेयाः च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहु शंखान् दद्मु पृथक् पृथक्। ओम। श्लोक 19 सघोषो धातराष्ट्रारां हृदयानि विदारयत् नभश्च पृथ्वीं च तुमुलो व्यनुनादयन्। सरलीकरण। सघोषः धातराष्ट्रारां हृदयान् विदारयत् नभः च पृथ्वीं च एव तुमुलः व्यनुनादयन्। श्लोक 20 अथ व्यवस्थितान् दृष्ट्वा धृतराष्ट्रः कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यमिदमाह महीपते सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युत। अब इसका सरलीकरण। अथ व्यवस्थितान् दृष्ट्वा धृतराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्र संपाते धनुः उद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदम् आह महीपते सेनयोः उभयोः मध्ये रथं स्थापय मे अच्युत। ओम। अर्जुनवाद एवदेतान् निरीक्षे अहं योद्धुकामान् अवस्थितान् कर्मया सह योद्धान् स्मिन् रणसमुद्यमे। 22। अब सरलीकरण इसका। यावत् एतान् निरीक्षे अहं योद्धुकामान् अवस्थितान् कैः मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। श्लोक 23 योत्स्यमानान् वेक्षे अहं न एते यत्र समागताः धृतराष्ट्रस्य दुर्बुद्ध्योर्युद्धे प्रियचिकीर्षवः। सरलीकरण। योत्स्यमानान् अवेक्षे अहं य एते अत्र समागताः धृतराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। ओम। अब श्लोक 24
एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोर्भयोर्मध्ये स्थापित्वा रथोत्तमम्। सरलीकरण। एवं उक्तः ऋषिकेशः गुडाकेशेन भारत ये सेनयोः उभयोः मध्ये स्थापित्वा रथोत्तमम्। श्लोक 25। भीष्म द्रोण प्रमुखता सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति। सरलीकरण। भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुन् इति। ओम। तत्रा पश्यति सितान् पार्थ पितृनत् पितामहान् आचार्यान् मातुलान् भ्रातान् पुत्रान् पौत्रान् सखीस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। अब इसका सरलीकरण। तत्र अपश्यत् स्थितान् पार्थः पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा श्वशुरान् सुहृदः च एव सेनयोः उभयोः अपि। ओम। श्लोक 27। तान् समीक्ष्य सा कौन्तेय सर्वान् बन्धून् वस्थितान् कृपया पर्याविष्टो विषीदन् इदं ब्रवीत। सरलीकरण। तान् समीक्ष्य सा कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया पर्या आविष्टः विषीदन् इदम् अब्रवीत। श्लोक 28। अर्जुनवाच। दृष्ट्वेवं स्वजनं कृष्णयूत्सं समुपस्थितं सीदन्तिमं गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते। सरलीकरण। दृष्ट्वा इमं स्वजनं कृष्णयूत्सं समुपस्थितं सीदन्तिमं गात्राणि मुखं च परिशुष्यति वेपतुः च शरीरे मे रोमहर्षः च जायते। इसमें श्लोक 28 और 29 था। अगला है श्लोक 30। गांडीवं संसृते हस्तास्त्वक्च परिदहते न च शक्नोमि वस्थातुं भ्रमतीव च मे मनः। अब सरलीकरण। गांडीवं संसृते हस्तास्त्वक्च एव परिदहते न च शक्नोमि अवस्थातुं भ्रमति इव च मे मनः। ओम। श्लोक 31। निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजन्माहवे। इसका सरलीकरण। निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयः अनुपश्यामि हत्वा स्वजन आहवे। श्लोक 32। न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविंद किं भोगैर्जीवितेन वा। अब इसका सरलीकरण। न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं न राज्येन गोविंद किं भोगैः जीवितेन वा। श्लोक 33। येषामर्थे कांक्षितं नो राज्यं भोगाः सुखानि च इमे अवस्थिता युद्धे प्राणास्त्यक्त्वा धनानि च। अब इसका सरलीकरण। येषाम् अर्थे कांक्षितं नः राज्यं भोगाः सुखानि च ते इमे अवस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च। अब श्लोक 34। आचार्याः पितरः पुत्रास्तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा। सरलीकरण। आचार्याः पितरः पुत्राः तथा एव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनः तथा। श्लोक 35। एतान् हन्तुमिच्छामि यज्ञतोऽपि मधुसूदन अप्त्रिलोकराज्यस्य हेतोः किं नु मही कृते। सरलीकरण। एतान् न हन्तुम् इच्छामि यज्ञतः अपि मधुसूदन अपि त्रिलोकराज्यस्य हेतोः किं नु मही कृते। श्लोक 36। निहत्र धात्राष्टान्नः का प्रीति स्यात् जनार्दन पापमेवाश्रयेदिस्मान्नः त्वयितात्
नाततायिनः। अब इसका सरलीकरण, निहत्य धृतराष्ट्रान् नः का प्रीति स्यात् जनार्दन, पापम एव च आश्रयेत् अस्मान् हत्वा एतान् आततायिनः। ओम ओम तस्मान्नार्हा वयं हन्तुं धृतराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। श्लोक 37 का सरलीकरण, तस्मात् न अर्हाः वयं हन्तुं धृतराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। अब श्लोक 38 और 39, यद्यप्येतेन पश्यामि लोभोपहत सह कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम्, कथं न गेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन। अब इसका सरलीकरण, यद्यपि एतेन पश्यन्ति लोभोपहत कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम्, कथं न गेयम् अस्माभिः पापात् अस्मात् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिः जनार्दन। ओम। श्लोक 40, कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः, धर्मे नष्टे कुलं कृष्णं धर्मो अभिभवत्यतु। सरलीकरण, कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः, धर्मे नष्टे कुलं कृष्णं अधर्मः अभिभवति तत्। श्लोक इसका सरलीकरण। अब श्लोक 41, अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः, स्त्रीषु दुष्टासु शुभाश्रये जायते बलशंकरः। सरलीकरण, अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः, स्त्रीषु दुष्टासु शुभाश्रये जायते बलशंकरः। श्लोक 42, शंकरो नरकायो कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदक्रियाः। ओम। सरलीकरण, शंकरः नरकाय एव कुलघ्नानां कुलस्य च पतन्ति पितरः हि येषां लुप्तपिण्डोदक्रियाः। ओम। अब श्लोक 43, दोषैरेतैः कुलघ्नानां वर्णशंकरकारकैः उत्स्यादन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। सरलीकरण, दोषैः एतैः कुलघ्नानां वर्णशंकरकारकैः उत्स्यादन्ते जातिधर्माः कुलधर्माः च शाश्वताः। अब श्लोक 44, उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके अनीतं वासो भवतीति नुशुश्रुम। सरलीकरण, उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके अनियतं वासः भवति इति अनुशुश्रुम। श्लोक 45, अहोवत् महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः। सरलीकरण, अहोवत् महत्पापं कर्तुं व्यवसिताः वयं यत् राजसुखलोभेन हन्तुं स्वजन उद्यताः। 46, यदि मां प्रतीकारं शस्त्रपाणयः धृतराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत्। अब इसका सरलीकरण, यदि मां अप्रतीकारम अशस्त्रम शस्त्रपाणयः धृतराष्ट्राः रणे हन्युः तत् मे क्षेमतरं भवेत्। ओम। अब श्लोक 47 और इस अध्याय का अंतिम श्लोक, एव मुक्त्वा अर्जुनः शंखे रथोपस्थः उपाविशत् विसृज्य शस्त्रं चापं शोक संविघ्नमानसः। ओम। सरलीकरण, एवं मुक्त्वा अर्जुनः शंखे रथोपस्थे उपाविशत् विसृज्य शस्त्रं चापं शोक संविघ्नमानसः। ओम। प्रथमोऽध्याय। ओम तत्सत्। ओम परमात्मने नमः। ओम।